नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसह राजन् जायते सततं नृणा पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगोरविः भगत्वश्चार्यमाहंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिर्प्रभाकरः विभावसुर्वेदकर्ता वेदाङ्गो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुः भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहिताङ्गस्तमोऽनुतः जगन्नाथोरविन्दाक्षः कालात्मा काश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः जपाकुसुमसङ्काशो भास्वान् अदितिनन्दनः त्वान्ते भसिंहः सर्वात्मा लोकनेद्रोमि कर्तनः मार्ताण्डो मिहिरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर पिता जयः सहस्ररश्मिर्तरणिः भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता ददृकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलोऽयमश्चैव नैरृतो वरुणो निलः श्रीदयेशान इन्दुश्च भौमः सौम्यो गुरुः कविः शौरिर्विधुन्दुदक्केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः ययेतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणाम् च विशेषतः सद्यः सुखमवाप्नोति च